गुरुर्ब्रह्मा गुरुर्विष्णु गुरुदेव महेश्वराय गुरु साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। माता पितृभ्यो नमः। श्रीमन्नारायण रामादिभ्यो नमः। श्रीमते रामाजन्म श्री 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 भारद्वाज गुरुभ्यो नमः। श्री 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 परमश्री द्वापय गुरुभ्यो नमः। श्री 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 त्रिदंड श्रीमन्नारायण रामानुजन स्वामी गुरुभ्यो नमः। ओम नमो वेंकटेशाय। तुमकुंटलोनी స్వయంభూ సింహముఖ శ్రీ కళ్యాణ వెంకటేశ్వర స్వామి క్షేత్రంలో ప్రతిరోజు కూడా వేద పఠనంలో భాగంగా ఈరోజు హరి ఓం ధదిక్రాన్న ఇదను చర్గి రామ విశ్వాన్మాముషసః సోదయంతో अपामग्ने रुषसः सूर्यस्य बृहस्पतेराङ्गिरसस्य जिष्णोः सत्त्वाभरिशोगविशोदुवन्यसस्रवस्याधिश उषसस्तुरन्यसत् सत्योद्रवोद्रवरः पतङ्गरोदधिक्रावेशमोर्ध्यं स्वर्जनत् उतस्मास्य द्रवणस्तुरन्यतः पर्णन्नवेरनुवाजिप्रगर्धिनः श्येनस्येवद्रजतो अङ्गसम्परिदधक्रावन्नः सहोर्ज्यातरित्रतः उतस्य वाजीक्षिपनिं तुरन्यतिग्रीवायां बद्धो अपि कक्षासने क्रतुं दधिक्रा अनुसन्तवीत्वत् पदामं कांस्यन्वावनीभनद् हंसः शुचिषद् वसुरन्तरिक्षसद्धोतावेदिशदतिर्धुरोनसद् नृषद् परसद्धृतसद्व्योमसदब्जागोजारुतझा अद्रिजारुतम्। ओम शांति शांति शांति।